ം പരമസുഖദം കേലം ജ്ഞാനമൂർത്തിഗനസദം തലക്ഷ്യം एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतं भावातीतं त्रिगुणरहितं तं नमामि सद्गुरु रात्रौ दशवादनसमये परमहंसः किञ्चित् यवागूं पीत्वा शय्यायां संविष्टवानस्ति अस्ति मास्तरः तस्य पादौ संवाहयन्नस्ति कतिपयनिमेषाणामनन्तरं तस्य शरीरस्य विशेषतः हृदयप्रदेशस्य अभिमर्शनं कर्तुम् उक्तवान् लघुनिद्रानन्तरं मास्टरं त्वं गत्वा स्वपिः इति उक्तवान् पञ्चाशीत्युत्तर अष्टादशशततमवर्षस्य आगस्ट् मासस्य अष्टाविंशः दिनाङ्कः श्रावणकृष्णतृतीया शुक्रवासरः प्रातः अभवत् परमहंसः शय्यायाः उत्थाय भगवती ध्यानं कृत्वा प्रातःकृत्यानि सर्वाणि समाप्य स्वस्य लघुमञ्चे उपविष्टवान् अस्ति मास्टरः रोगग्रस्ताः सर्वदा स्वस्य रोगस्य विषये एव चिन्तयन्तः भवन्ति किन्तु भवान् एतावान् रोगग्रस्तः चेदपि भवान् भगवतः ऋते अन्यत् किमपि न चिन्तयति श्रीरामकृष्णः हसन् बलरामः अवदत् भवानेव एवं रोगग्रस्तः एवं सति वयं रोगग्रस्ताः भवामः चेत् तस्मिन् आश्चर्यं किम् अस्ति इति सीतावियोगात् रामः स्वस्य धनुः उन्नेतुं न शक्तवान् यत् तत् दृष्ट्वा लक्ष्मणः भृशं आश्चर्यचकित हा अभावत् येसु परमाहम्सयोहो साम्याम्शाह मास्टर रहा येसु अभी स्वस्य भक्ता नाम दुःखम् दृष्टवा सोढुम् रुदितवान् इति श्रीरामकृष्णः तेषां किम् अभवत् मास्टरः मेरी मार्था च इति द्वे सोदर्यौ आस्ताम् तयोः लेसरस्नामकसोदरः आसीत् एते त्रयः अपि ः भक्ताः लेसरस् मरणं प्राप्तवान् येसुः तेषां गृहं प्रस्थितवान् आसीत् मेरी धावन्ती गत्वा तं मार्गे एव मिलित्वा तस्य पादयोः पतित्वा रुदती अवदत् प्रभो भवान् यदि किञ्चित् पूर्वम् आगमिष्यत् तर्हि सः न अमरिष्यत इति तस्याः रोदनं दृष्ट्वा एसुः अपि रोदनम् आरब्धवान् इति पश्चात् येषुः लेसरस् समाधिसमीपं गत्वा तं तस्य नाम्ना आहूतवान् इति सहसा लेसरस् जीवित्वा उत्थाय बहिः आगतवान् इति श्रीरामकृष्णः तत्सर्वं मया न शक्यते मास्टरः भवान् उद्देशपूर्वकं तथा न करोति तत्सर्वम् अद्भुतकर्म अतः एव भवान् तत्सर्वं न करोति यदि तत्सर्वं क्रियते तर्हि जनानाम् अवधानं देहं प्रति एव गच्छति शुद्धभक्तिं प्रति न भवति अतः एव भवान् तत्सर्वं कृत्वा न दर्शयति भवान् येसु च भवतोः अनेकानि सादृश्यानि सन्ति